मूकपञ्चशती कटाक्षशतकं 21-30 पीयूषवर्षशिशिरास्फुटदुद्बलश्री मैत्री निसर्गमधुरा कृततारकाप्तिः कामाक्षि संश्रितवती वपुरष्टमूर्तेः ज्योत्स्नायते भगवती त्वदपाङ्गमाला अम्बस्मर प्रतिपठस्य वपुर्मनोज्ञम् अम्बोजगाननमिवाञ्छितकण्टकाभम् भृङ्गीव चुम्बति सदैव सपक्षपाता कामाक्षि कोमलरुचिः त्वदपाङ्गमाला केशप्रभापटलनीलवितानजाले कामाक्षि कुण्डलमणिच्छविदीपशोभे शङ्के कटाक्षरुचिः अङ्गतले कृपाख्या शैलूषिका नटति शङ्करवल्लभेते अत्यन्तशीतलम् अतन्त्रयतु क्षणार्थम् अस्तोकविभ्रमम् अनङ्गविलासकन्दम् अल्पस्मिताधृतम् अपारकृपाप्रवाहम् अक्षिप्ररोरः मचिरान्मयी कामकोटी मन्दाक्षरागतरळि कृतिपारतन्त्र्यात् कामाक्षि मन्तरतरां त्वदपाङ्गडोलाम् आरुह्य मन्दमति कौतुकशालि चक्षुः आनन्दमेति मुहुः अर्धशशाङ्कमौळेः त्रयम्बकं त्रिपुरसुन्दरि हर्म्यभूमिः अङ्गं विहारसरसी करुणाप्रवाहः दासश्च वासवमुखाः परिपालनीयं कामाक्षि विश्वमपि वीक्षण भूभृतस्ते वागीश्वरी सगचरी नियमेन लक्ष्मीः भ्रूवल्लरी वशकरी भुवनानि गेहम् रूपं त्रिलोकनयनामृदम् अम्ब तेषां कामाक्षियेषु तव वीक्षणपारतन्त्री माहेश्वरं झटिति मानसमीनमम्ब कामाक्षि धैर्यजलधौ नितरां निमग्नं जालेन शृङ्गलयति त्वदपाङ्गनाम्ना विस्तारितेन विषमायुध दाशकोऽसौ उन्मथ्य बोधकमलाकरम् अम्बजाट्यं स्तम्भेरमं मम मनो विपिने भ्रमन्तं कुण्टीकुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षि तावक कटाक्षमहाङ्कुशेन उद्वेलितस्तपहितैर्ललितैर्विलासैः उत्थाय देवि तव काड कटाक्षकुञ्जात् दूरं पलाययतु मोहमृगीकुलं मे कामाक्षि सत्वरम् अनुग्रहकेसरीन्द्रः स्नेहार्द्रितं विदलितोत्पलकान्तिचोरां जेतारमेव जगदीश्वरि जेतु कामः मानोद्धतो मकरकेतुर सौधुनीते कामाक्षि तावक कटाक्ष कृपानवल्लीम्।